सरस्वती नृत्यतु वाचि मे सदा सुप्रभातं सर्वेभ्यः छात्रेभ्यः स्वागतं शुभस्वागतं सप्तम्यां कक्षायां प्रियछात्राः अद्यतनकक्षायां वयं मासिक्यां परीक्षायां प्रदत्तं प्रश्नपत्रं पश्यामः। तत्र कानि साधु उत्तराणि कानि असाधु उत्तराणि च इति जानीमः। My dear students, welcome to online classes. In today's class, we are going to discuss the question paper which was recently given in the monthly test. So we are going to discuss. As you know, the exam was held on 4th September and it was the set B which was given to you. And here there were 20 questions and each question had 4 multiple choices. बहुविकल्पात्मकाः प्रश्नाः. विकल्पः means options. बहुविकल्पाः many options. Each question had 4 options. This is the first time that all the exams were conducted with multiple choice. बहुविकल्पात्मकाः प्रश्नाः. एवमेव CBSE has given this pattern that even in the midterm also will be conducted with the MCQs for 9th and 10th. So maybe even for the 7th it may be continued. Let us see. As I have told you, the questions will come from Hasya Balakavi Sammelanam or from the Sadachara. I hope these are all the B set questions have come from Hasya Balakavi Sammelanam. प्रथमः प्रश्नः अस्ति बालः अस्य पर्यायः भवति शिशुः पिता सैनिकः बलम् सैनिकः अथवा बलम् उत्तरं किं भवति उत्तरं एतत् स्वीकुर्मः हाँ उत्तरं भवति शिशुः बालः नाम शिशुः इति उत्तरम् द्वितीयः प्रश्नः हर्षः अस्य पर्यायः भवति प्रसन्नता वर्षः शिरः कर्म अस्य उत्तरं किं भवति प्रसन्नता हर्ष आनन्दः प्रसन्नता वैद्यः अस्य पर्यायः भवति चिकित्सकः मित्रं मानवः कविः वैद्यः इत्यस्य उत्तरं चिकित्सकः इति सहोदरः अस्य पर्यायः भवति यमराज सहोदरा इति अस्ति शत्रुः मित्रं भ्राता भगिनी इति विकल्पचतुष्टयम् अस्ति उत्तरं भवति भ्राता सम्यक् उक्तं प्रिन्स् पुण्य पञ्चमः प्रश्नः धनम् अस्य पर्यायः भवति वित्तम् अमृतं प्राणः राजा उत्तरं वित्तं सम्यक् वित्तम् इति उत्तरं भवति षष्ठप्रश्नः अस्ति रसिकः अस्य विलोमपदम् अत्र पर्यायपदं नास्ति विलोमपदं वक्तव्यं विलोमः नाम विरुद्धार्थकं पदं वक्तव्यं सेवकः मूषकः गायकः अरसिकः उत्तरं भवति अरसिकः रसिकः अरसिकः रसिकः सः भवति यः काव्ये रुचिं स्थापयति यस्य काव्ये रुचिः न भवति सः अरसिकः भवति आधुनिकः अस्य विलोमपदं भवति पुरातनः नूतनः जनः मनः किम् उत्तरं पुरातनः सम्यक् उत्तमम्
अष्टमः प्रश्नः उपरि अस्य विलोमपदं भवति ऊर्ध्वं पूर्वं अनृतम् अधः अधः उपरि इत्यस्य विलोमपदम् अधः उपरि अप् अधः डौन् सम्यक् नवमः प्रश्नः सर्वत्र अस्य विलोमपदं भवति सर्वत्र एवरीवेयर कुत्र अत्र तत्र एकत्र किं भवति सर्वत्र एवरीवेयर एकत्र मीन्स ओनली वन प्लेस सम्यक् कुत्र मीन्स वेर अत्र मीन्स हियर तत्र मीन्स देर सो एकत्र दशमः प्रश्नः अस्ति पौष्टिकः ऋणं कृत्वा घृतं पिबेत् पौष्टिकः एव पदार्थः सेव्यः अस्य विलोमपदं भवति अपौष्टिकः अकृतम् उत्तमं स्वच्छता अपौष्टिकः अपौष्टिकः इति भवति यमः प्राणान् हरति अस्य प्रश्नार्थकं भवति यमः यमः पुल्लिङ्गे अस्ति कः कौ के केषु प्रश्नः यमः कः यमः इत्यस्य कः सर्वदा पौष्टिकम् आहारं खादामः सर्वदा अस्य प्रश्नार्थकं भवति कदा कुत्र कति कथं सर्वदा always kada means when kutra means where kati means how many katham means how प्रश्न निर्मार्थं किं भवति कदा इति भवति त्रयोदशः प्रश्नः नरः कलहं कृत्वा दुःखी भवति कलहम् अस्य प्रश्नार्थकं भवति कः कं के कस्य कलहम् इति कलहः कलहौ कलहाः कलहं द्वितीय विभक्ति एकवचनं कः कौ के कं कौ कान् इति भवति विकल्पाः सन्ति कः कं के कस्य उत्तरं भवति कम् इति ऋणं कृत्वा घृतं पिबेत् अस्य प्रश्नार्थकं भवति कः किं के कान् किं भवति किं घृतं फलं फले फलानि घृतं घृते घृतानि किं के कानि इति भवति अनन्तरं पञ्चदशः प्रश्नः अत्र आगच्छति श्रमेण ऋणस्य प्रत्यर्पणं कुर्यात् श्रमेण तृतीया विभक्ति एकवचनम् अस्ति कस्मै कस्मात् केन कस्मिन् कस्मै चतुर्थी विभक्तिः कस्मात् इति पंचमी विभक्तिः केन इति तृतीया विभक्तिः कस्मिन् इति सप्तमी विभक्तिः अत्र तृतीया विभक्तिः अस्ति तस्मात् किं भवति केन so I think I should teach you once again how to frame the questions is it 16th question षोडशतम प्रश्नं पश्यामः कस्य पोषणम् उचितम् कस्य पोषणम् उचितम् अस्य उत्तरं भवति शरीरस्य सदा वैद्यस्य यमस्य
Who should be feeded well? Body, always, doctors and yama. कस्य पोषणम् उचितं भवति? शरीरस्य पोषणम् उचितं भवति। चार्वाकः वदति खलु, तुन्दिलः शरीराणि पुनः पुनः। 17 प्रश्नः। कलहेन मनुष्यः किं भवति? कलहेन मनुष्यः किं भवति? दुःखी भवति, सुखी भवति, मनुष्यः भवति, मित्रं भवति। By fighting, what happens to man? He will be sad, he will be happy, he will be a human, and he will be a friend. Kim na bhavati? Sir, it is written Kim na bhavati. Kim na bhavati. What he will not become? So the answer is dukhi. Sa nasti sukhi na bhavati. The man will not be happy after fighting. 18 प्रश्नः। किं ब्रूयात्? What should you speak? सत्यं ब्रूयात्, प्रियं ब्रूयात्, न ब्रूयात् सत्यम प्रियं, प्रियंच नानृतं ब्रूयात्, एष धर्मः सनातनः। किं ब्रूयात्? सत्यं ब्रूयात्, प्रियं ब्रूयात्, अप्रियं ब्रूयात्, अथवा सर्वं ब्रूयात्? सत्यं सत्यं ब्रूयात्. Always you should speak truth. If somebody has written priyam, then it is also correct. Satyam priyam cha bruyat iti bhavet. 19 प्रश्नः अस्ति। सर्वदा कं सेवेता? Whom should you? मातरं गुरुं सर्वम्। अत्र किमस्ति? मातरं पितरं गुरुं सर्वम् इति अस्ति। मातरं मातरं पितरं तथा श्रेष्ठं जनं गुरुंचापि मातरं पितरं तथा मनसा कर्मणा वाचा सेवेत सततं सदा. So it should be मातरं पितरं गुरुं. So it should be the all three. सर्वम् इति उत्तरं भवति। अन्तिमः प्रश्नः। शरीरस्थः रिपुः कः? आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः, नास्त्युद्यमसमो बन्धुः, कृत्वायं नावसीदति इति श्लोकः अस्ति। शरीरस्थः रिपुः कः? उद्यमः, आलस्यं, मनुष्यः, बन्धुः। उत्तरम् अस्ति आलस्यम्। एवं भवद्भिः उत्तराणि लेखनीयानि। पुनरेकवारं केवलम् उत्तराणि पश्यामः। प्रश्नं पठित्वा तस्य उत्तरमपि पठामि। बालः अस्य पर्यायः भवति शिशुः। हर्षः अस्य पर्यायः भवति प्रसन्नता। वैद्यः अस्य पर्यायः भवति चिकित्सकः। सहोदरः अस्य पर्यायः भवति भ्राता। धनम् अस्य पर्यायः भवति वित्तम्। रसिकः अस्य विलोमपदं भवति अरसिकः। आधुनिकः अस्य विलोमपदं भवति पुरातनः। उपरि अस्य विलोमपदं भवति अधः। 9 प्रश्नः। सर्वत्र अस्य विलोमपदं भवति एकत्र। पौष्टिकः अस्य विलोमपदं भवति अपौष्टिकः। यमः प्राणान् हरति अस्य प्रश्नार्थकं भवति कः? सर्वदा पौष्टिकम् आहारं खादामः प्रश्नार्थकं कदा इति। 13 प्रश्नः। नरः कलहं कृत्वा दुःखी भवति अस्य प्रश्नार्थकं भवति कम्? ऋणं कृत्वा घृतं पिबेत् अस्य प्रश्नार्थकं भवति किम्?
श्रमेण ऋणस्य प्रत्यर्पणं कुर्यात्। अस्य प्रश्नार्थकं भवति केन कस्य पोषणम् उचितम्। अस्य उत्तरं भवति शरीरस्य। कलहेन मनुष्यः किं न भवति। उत्तरं सुखी। अष्टादशः प्रश्नः किं ब्रूयात्। अस्य उत्तरं भवति सत्यं ब्रूयात्, प्रियं ब्रूयात्। सर्वदा कं सेवेत। अस्य उत्तरं भवति सर्वम्, अर्थात् मातरं पितरं गुरुं सर्वमपि उत्तरं भवति। 20तमः प्रश्नः शरीरस्थः रिपुः कः। अस्य उत्तरं भवति आलस्यम्। उत्तरं किं भवति? आलस्यम् इति भवति। अहं चिन्तयामि सर्वेपि सम्यक् उत्तराणि लिखितवन्तः स्युः। Sir, Yes, please. so please tell me a meaning of servant. Sarva means everything, all four, all three. Here three options are given, no? All three options are correct. Sir, in the second question, what is the meaning of E? E, karma, hard work. Shiraha. Shiraha. Shiraha, head. Shiraha, lalataha, bruhu. Eyebrows are called bruhu. Nasika. Nasika means nose. Oshtaha. Oshtaha means lip. Smashru, munch. Okay. Smashru. Kapolaha, cheek. Cheek is called kapolaha. Karnaha. Karnaha shrotram इत्यपि वदामः। एषः भवति केशः। नयनं, नेत्रं, अक्षि, लोचनं। Got it? These are the parts of the head. Shiraha means head. Shiraha mastakam means also head. Sir, what does Bhagini mean? Bhagini, sister. Brata, brother. Bhagini, sister. Anything else you want to know? Any other options you did not understand? Do you know this? Mushakaha? Udam. Sir, but Mushaka means chuha. Chuha, rat. Sir, Ah. in first question, fourth option is Balam, no, sir. Balam Yes. means strong, no, sir? Balam means strength, Shaktihi. Strength. Varshaha means what? Varshaha means year. Varsha आकारांत स्त्रीलिंगे भवति चेत् rain, वृष्टिः. Understand difference? See, Varshaha means year, 1 year. Varsha means barish, that is the rain. Any other new words? Bhagini, Raja, Sevakaha, Mushakaha, Arasikaha, you know this. Nutanaha. Urdhvam. What is meaning of Urdhvam? Urdhvam means upari. Purvam means back, once upon a time. Purvam. Purvam means east also, but it is Purvam, once upon a time. Then Anrutam means lie. Lie or jhoot. Jhoot. This all of you know. So, did I teach you how to frame the questions?
I will teach you. I will teach you how to frame the questions. Okay, that will help you. Okay. I hope all of you got all the correct answers. Sir, what is the meaning of Udayam? Udayam, sunrise.